अथ भौम मंत्र मंगल मंत्र। ओम क्रां क्रीं क्रों सः भौमाय नमः। ओम क्रां क्रीं क्रों सः भौमाय नमः। ओम क्रां क्रीं क्रों सः भौमाय नमः। मंगल स्तोत्रम्। ओम ऋणमोचन मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्ता च हर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अंगारकर्ष्येत पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवान् भक्तवत्सल त्वां नमामि ममाशेषं ऋणम् आशु विमोचय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यतु मम सर्वदा अतीवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूणां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिः 12 श्लोकैर्स्तौति च धराश्रुतं महतीं श्रियमाप्नोति अपरो धनदो युवा इति ऋणमोचन मंगलस्तोत्र सम्पूर्णम्।